बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते
बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु
यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ
ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम्। ॐ बृहस्पते नमः। ॐ
बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ
बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ
बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ
बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ
बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः। ॐ बृहस्पते अतियदर्यो अर्हादद्युं द्विभाति क्रतमज्जनेषु यदिदयच्छवसर्तः प्रजात तदस्मासु द्रविणं धेहि चित्रम् ॐ बृहस्पते नमः।